ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 87तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 87तमे पाठे वयं यद्यत् पठितवन्तः तद् एकवारं स्मरामः। तत्र 37अधिक300 धातोः आरभ्य 60300तमं धातुं यावत् वयं धातूनाम् अर्थसहितं रूपाणि पठितवन्तः, ज्ञातवन्तः, उक्तवन्तः। तत्र लुठ उठ उपघाते ऊठ इत्येके, पिठ हिंसा संक्लेशनयोः, षठ कैतवे च, शुठ प्रतिघाते च, शुठि शोषणे, रुठि लुठि गतौ च, चुड्ड भावकरणे, अड्ड अभियोगे, कड्ड कार्कश्ये, क्रीडृ विहारे, तुड्र तोडने, तूड्र इत्येके, हुड्र हूड्र होड्र गतौ, रौड्र अनादरे, रोड्र लोड्र उन्मादे, अड उद्यमे, लडविलासे, कडमदे इति एतान् धातून् वयं पठितवन्तः। ततः एवम् अग्रे अस्माभिः अधुना पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अदिति अड्डधातोः क्विपि पूर्ववत् रूपं कदिति कड्डधातोः क्विपि रूपम् इत्यादीति आदिना जष्ट्वेन च्युदित्यादिसङ्ग्रहः एकत्वस्मरणादिति शिक्षादौ इति शेषः इति व्याख्यायाम् इमाः पङ्क्तयः आसन्। अन्ते गतपाठस्य अन्ते इदानीम् अयं च पाठः तदेव 87तमः पाठः प्रवृत्तः। अधुना तावत् भुवादिप्रकरणस्यास्य 88तमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र 88तमे अस्मिन् पाठे अग्रे धातुः पठ्यते। तदेव एतदुक्तं खलु कड मदे इति, कडति, तत्रैव अन्येषां मते कडि इत्यपि भवति, कडि इत्येके इति कथयन्नस्ति अग्रे। अतः अयं धातुः अधुना अस्माभिः अत्र पठ्यते, कडि इत्येके। मूले एकं रूपं प्रदत्तं वर्तते, कण्डति, यतोहि इदित् वर्तते, इदित्वा नुं भवति, अतः। तर्हि कथं रूपाणि? कण्डति कण्डतः कण्डन्ति कण्डसि कण्डथः कण्डथः कण्डामि कण्डावः कण्डामः। लिट् चकण्ड चकण्डतुः चकण्डुः चकण्ड चकण्डिथ चकण्ड चकण्ड चकण्डिव चकण्डिम। तदनन्तरं लुट् कण्डिता कण्डितारौ कण्डितारः कण्डितासि कण्डितास्थः कण्डितास्थ कण्डितास्म कण्डितास्वः कण्डितास्मः। लृट् कण्डिष्यति कण्डिष्यतः कण्डिष्यन्ति कण्डिष्यसि कण्डिष्यथः कण्डिष्यथः कण्डिष्यामि कण्डिष्यावः कण्डिष्यामः। लोट् कण्डतु कण्डतात् कण्डतां कण्डन्तु कण्ड कण्डतात् कण्डतं कण्डत कण्डानि कण्डाव कण्डाम। लङ् अकण्डत् अकण्डताम् अकण्डन् अकण्डः अकण्डतम् अकण्डत अकण्डम् अकण्डाव अकण्डाम। लिङ् कण्डेत् कण्डेतां कण्डेयुः कण्डेः कण्डितं कण्डेत कण्डेयं कण्डेव कण्डेम। आशीर्लिङ् कण्ड्यात् कण्ड्यास्तां कण्ड्यासुः कण्ड्याः कण्ड्यास्तं कण्ड्यास्त कण्ड्यासं कण्ड्यास्व कण्ड्यास्म। लुङ् अकण्डीत् अकण्डिष्टाम् अकण्डिषुः अकण्डीः अकण्डिष्टम् अकण्डिष्ट अकण्डीः
अकण्डिशम् अकण्डिष्व अकण्डिष्म लृङ् अकण्डिष्यत् अकण्डिष्यताम् अकण्डिष्यन् अकण्डिष्यः अकण्डिष्यतम् अकण्डिष्यत अकण्डिष्यम् अकण्डिष्याव अकण्डिष्याम। सम्यक्। अग्रे गडिवदनैकदेशे इति कथयति। एवं तर्हि कथं रूपाणि? गण्डति गण्डति गण्डतः गण्डन्ति गण्डसि गण्डतः गण्डतः गण्डामि गण्डावः गण्डामः लुङ् नैव लिट् जगण्ड जगण्डतुः जगण्डुः जगण्डिथ जगण्डथुः जगण्ड जगण्ड जगण्डिव जगण्डिम लुट् गण्डिता गण्डितारौ गण्डितारः गण्डितासि गण्डितास्थः गण्डितास्थ गण्डितास्मि गण्डितास्वः गण्डितास्मः लृट् गण्डिष्यति गण्डिष्यतः गण्डिष्यन्ति गण्डिष्यसि गण्डिष्यथः गण्डिष्यथः गण्डिष्यामि गण्डिष्यावः गण्डिष्यामः लोट् गण्डतु गण्डतात् गण्डतां गण्डन्तु गण्डतात् गण्डतं गण्डत गण्डानि गण्डाव गण्डाम लङ् अगण्डत् अगण्डताम् अगण्डन् अगण्डः अगण्डतम् अगण्डत अगण्डम् अगण्डाव अगण्डाम लिङ् गण्डेत गण्डेतां गण्डेयुः गण्डेः गण्डेतं गण्डेत गण्डेयं गण्डेव गण्डेम आश्रीलिङ् गण्डयात् गण्डयास्तां गण्डयासुः गण्डयाः गण्डयास्तं गण्डयास्त गण्डयासं गण्डयास्व गण्डयास्म लुङ् अगण्डीत् अगण्डिष्टाम् अगण्डिषुः अगण्डीः अगण्डिष्टम् अगण्डिष्ट अगण्डिषम् अगण्डिष्व अगण्डिष्म ततश्च लृङ् अगण्डिष्यत् अगण्डिष्यताम् अगण्डिष्यन् अगण्डिष्यः अगण्डिष्यतम् अगण्डिष्यत अगण्डिष्यम् अगण्डिष्याव अगण्डिष्याम इति। सम्यक्। तत्र कथयति अग्रे इति टवर्गीयान्ताः पूर्वम् आरब्धमासीत् खलु अथ गड्यन्ताः परस्मैपदिनः एकसप्ततिः एते आसन्। सम्यक्। इदानीं तावत् तत्र कथयति अग्रे व्याख्याता किञ्चित् गडीविषये कथयन्नस्ति किं तवर्गान्तेषु गडीति गतं परस्मैपदिनः शौठृ गर्भ इत्यादयो गताः। तत्र किम् उक्तवान्? तवर्गान्तेषु गडीति गतं तवर्गान्तेषु अपि क्वचित् गडी इति पठितम् इति भावः अत्रापि पठितं तर्हि तत्र अर्थभेदः स्यात् इति द्रष्टव्यम्। अस्तु तर्हि कूचुटुतुपु इदानीं पुनः अग्रे पवर्गान्ताः पठ्यमानाः वर्तन्ते परन्तु आत्मनेपदिनः धातुः। तत्र कथयति अथ पवर्गीयान्ताः इति पूर्वं तु अथ गड्यन्ताः परस्मैपदिनः नाम टवर्गीयान्ताः आसन्ते। अस्तु तर्हि कथयति अथ पवर्गीयान्ताः कथयति तत्रानुदात्तेतः स्तोभत्यन्ताः चतुस्त्रिंशत् इति। तत्र ष्टुभुस्तम्भे इति पठिष्यते अग्रे धातुः तावत् पर्यन्तं चतुस्त्रिंशत् एते भवन्ति इति। अतः एते अधुना पठ्यन्ते इति कथयति। अस्तु तर्हि अत्र एकः विषयः अत्र अवधेयः। तत्र एतावता पूर्वमस्माभिः टवर्गीयान्ताः पठिताः खलु परस्मैपदिनः तदनन्तरं टवर्गीयान्ताः आत्मनेपदिनः एवं खलु कूचुटुतु ततः पूर्वं एवं चवर्गीयान्ताः नाम अत्र वर्गादिक्रमेणापि तथा क्रमः नास्ति खलु अग्रे पृष्ठे सन्ति वर्गाः कूचुटुतु पूर्वं यतोहि ततः पूर्वं चवर्गीयान्ताः दृश्यन्ते कूचुटु एवमेव गड्यन्ताः टवर्गीयान्ताः खलु तदनन्तरं परस्मैपदिनः टवर्गीयान्ताः षाड्रन्ताः पठिताः ततः पूर्वं चवर्गीयान्ताः पठिताः खलु ततः पूर्वं पश्यन्तु पूर्वं गत्वा
तत्र उक्तं खलु अथ द्विसप्ततितः परस्मैपदिनः चवर्गीयान्ताः आसन्। आम्, चवर्गीयान्तः। तदनन्तरं ततः पूर्वं कवर्गीयान्ताः आसन्। हा, अतः अस्मिन् क्रमे किञ्चित् अवधानं कर्तव्यं। कवर्गीयान्तः नाम आदौ पश्यन्तु, अथ कवर्गीयान्ताः अनुदात्तेतः 240 इति एवमुक्तं खलु। आदौ कवर्गीयान्ताः अनुदात्तेतः उक्तः, तदनन्तरं कवर्गीयान्तः परस्मैपदिनः, एवमेव चवर्गीयान्तः आत्मनेपदिनः उक्तः, चवर्गीयान्तः परस्मैपदिनः, एवं टवर्गीयान्तः आत्मनेपदिनः उक्तः, ततश्च टवर्गीयान्तः परस्मैपदिनः उक्तः। अधुना पवर्गीयान्तः आत्मनेपदिनः उच्यमानाः वर्तन्ते, तदनन्तरं पवर्गीयान्ताः परस्मैपदिनः वक्ष्यन्ते। ततः पूर्वं तु किञ्चित् पश्यामः। कवर्गीयान्तेभ्यः पूर्वं कथम् आरम्भः आसीत्। आम्, अथ 38 तवर्गीयान्ताः कूचुटु तु कूचुटु तु कूचुटु तु पु। अतः वर्गक्रमः नाश्रितः वा इति भाति। यतोहि चवर्गान् कूचुटु तु पु एवं कूचुटु तु टवर्गीयान्तेभ्यः परं तवर्गीयान्ताः भवेयुः। परन्तु अत्र तु अधुना वयं टवर्गीयान्तेभ्यः अनन्तरं पुनः अधुना पवर्गीयान्तान् पठन्तः स्मः। अतः वर्गक्रमः क्रमशः तथा आश्रितः दृश्यते इति द्रष्टव्यम्। आरम्भः एकवारं दृष्टिपातः कर्तव्यः अत्र। भवतु नाम, गच्छामः अग्रे। अथ पवर्गीयान्ताः इति कथयति तत्रानुदात्तेतः स्तोभत्यन्ताश्चतुस्त्रिंशत् इति पठितमेव। ततः अग्रे प्रथमः पवर्गान्तः धातुः पठ्यमानः वर्तते। 62-300तमः तिप्र इति। तिप्रुतेप्र ष्टिपृष्टेप्र क्षरणार्थाः कथयति। तिप्र इति प्रथमतृतीयौ इदुपुधौ नाम इकारः उपधायां वर्तते। तिप्र ष्टिप्र। द्वितीयचतुर्थौ एदुपधौ तेप्र ष्टेप्र इति भावः। द्वितीयचतुर्थौ शोपदेशौ सम्यक् तकारस्य ष्टुत्वेन टकारस्य निर्दिष्टतया दन्त्यपरकसादित्वात् एवं तदेव अत्र लक्षणं पूर्वं कृतमेव वर्तते। तल्लक्षणानुसारं शोपदेशत्वं वर्तते द्वितीयचतुर्थयोः। सम्यक्। ततः अग्रे आम् किं कथयति आद्य इति मूले किमुक्तम् आद्योऽनुदात्तः इति। कः तिप्र इति वा। तिप्रधातुरित्यर्थः। भाष्यादौ अनुदात्तोपदेशेषु अस्य पाठादिति भावः। बभ्राम इति विषये तु अग्रे पश्यामः। नैव कथा पठामः एव। मूले उक्तं क्षीरस्वामी त्वयं सेडिति बभ्राम नाम अयं सेड् अस्ति इति सेट्सु परिगणनं कृतवान् इति। अनुदात्तः वर्तते खलु। तत्र एकाच उपदेशेऽनुदात्तात् इति। अनुदात्तः चेत् एकाच उपदेशेऽनुदात्तात् इति इटनिषेधः प्रवर्तते खलु। अतः अत्र इडागमः न भविष्यति। क्षीरस्वामी एतं सेटम् एव नाम तत्र उदात्तम् इति मत्वा सेटम् इति उक्तवान्। अतः तस्य भ्रमः एव सः। कुतः भाष्यविरुद्धत्वात् इत्युक्तम्। आद्यस्योदाहरति ते पते इति मूले एकं रूपं दत्तं खलु ते पते। तर्हि कथं नाम तद् लघुपदगुणः भविष्यति किल। अतः ते पते ते पेते ते पन्ते ते पसे ते पेथे ते पध्वे ते पेते पावहे ते पामहे तदेव कथयति। शपि लघुपदगुणः इति। अग्रे तितिपे क्रादिनियमात् इट् इति।
तत्र तितिपे तितेपे इति आदौ मूले किमुक्तं तितिपे इत्येव उक्तं क्वथ्यम् इदं रूपं पश्यामः संयोगाल् लिट् किति कित्वात् न गुणः इति भावः अथ तितिपिष इत्यत्र एकाच उपदेशेन दात्तात् इति निषेधमाशङ्क्याः क्रादिनियमात् अस्तु भवतु तत्र प्रथमपुरुषधरि कथं रूपाणि तितेपे तिप तिप ए तितिप ए लघुपदगुणः तितेप ए एवं खलु तितेपे इति प्रथमपुरुषस्य एकवचनं द्विवचने तितिपा तितेपे तितिपारे एवं खलु नैव तितेपे तितिपाते एवं किल तत्र तदेव द्विवचने इदं भवति आतामिति प्रत्ययः भवति एत्वादिकं कृत्वा बहुवचने तितिपिरे अत्र लघुपदगुणः न भवति इति स्मर्तव्यं सम्यक् तत्र प्रथमपुरुषस्य एकवचने अपि गुणः न भवति खलु तितिपे इत्येव खलु तितेपे इति न गुणः न भविष्यत्येव खलु तदेव व्याख्यात्र उच्यमानं वर्तते खलु अतः मया असङ्गतमुक्तं तत्र तदेव कथनेऽस्ति शपि लघुपद नैव लघुपदगुणः तु लटि परन्तु लिटि तु न भविष्यति खलु लिटि तु तितिपे इत्येव कुतः यतोहि कित् परतः वर्तते असंयोगात् लिट् कित् तच्च एकवचने अपि वर्तते कित्वम् अतः गुणः न भवति अतः कथं रूपाणि तितिपे तितिपाते तितिपिरे सम्यक् अग्रे तदेव कथयति स्मारयति क्रादिनियमादिट् कथयति अथ तितिपिष इत्यत्र एकाच उपदेशेन दात्तात् इति निषेधमाशङ्क्य क्रादिनियमात् इट् इति क्रादिनियमः पूर्वं पठितः खलु तत्र कृभृस्तृ इत्यादि धातौ इत्यादिषु धातुषु कृभृस्तृ इत्यादीनां ग्रहणात् नाम एतेषामेव तत्र अजादीनां चेत् एतेषामेव वलादेः आर्धधातुकस्य इडागमस्य निषेधः अन्येषां तु भवति इति कारणात् अत्र इडागमः भवति अतः मध्यमपुरुषस्य एकवचने तितिप से इत्यवस्थायाम् इडागमः भवति तितिप ईसे षत्वं तितिपिषे इति रूपं सिद्धं भवति सम्यक् ततः द्विवचने तितिपिषे तितिपिषे तितिपाथे एवं खलु तितिपाथे तितिपिध्वे एवं च रूपाणि तत्र भवन्ति इति मध्यमपुरुषे उत्तमपुरुषे तितिपे तितिपिवहे तितिपिमहे एवं रूपाणि अत्रापि तदेव क्रादिनियमात् इट् समर्थव्यः सर्वदा अपि अग्रे तेप्ता इति कथयति अन्यत्र तु तत्र इडागमः भविष्यति तदेव कथयति लोडादौ तु मूले एकं रूपं दत्तं तेप्ता अत्र नाम इट् न भविष्यति तदेव एकाच उपदेशेन दात्तात् तर्हि क्रादिनियमः यः वर्तते सः वलादेः आर्धधातुक नाम एकाच उपदेशेन दात्तात् इत्येतस्मिन् विषये एतं विषयम् आदाय एव तत्र प्रवर्तते एवं खलु तत्र कृसृभृ इत्यत्र खलु अयं नियमः अस्माभिः पठितः किं तत्र उक्तं तत्र उक्तं यत् एभ्यः लिटः लिटः एव विषयः अन्यत्र तु एकाच उपदेशेन दात्तात् इति निषेधः प्रवर्तते एव खलु एभ्यः लिटः एण् स्यात् तदेव तत्र नियमः उक्तः क्रादीनां चतुर्णां ग्रहणं नियमार्थं प्रकृत्याश्रयः प्रत्ययाश्रयो वा यावान्निषेधः सः लिटः एव सः विषयः चेत् क्रादिभ्यः एव नान्येभ्यः ततश्च चतुर्णां थलि भारद्वाजनियमप्रापितस्य वमादिषु क्रादिनियमप्रापितस्य च इटः निषेधार्थम् इति स्मर्तव्यं सर्वदा अस्तु तर्हि अन्यत्र तु एकाच उपदेशेन दात्तात् इति निषेधः भविष्यत्येव अतः लुटि अपि तत्र तेप्ता इत्युक्तं तदेव तिप् तास् आ लघुपदगुणः
तेप्ता तेप्तारौ तेप्तारः तेप्ता से तेप्ता साथे तेप्ता द्वे तेप्ता हे तेप्ता स्वहे तेप्ता स्महे एवं खलु। तदनन्तरम् अग्रे लृट् भवति खलु। लृटः एकं रूपं दत्तं वर्तते तेप्स्यते। अतः तेप्स्यते तेप्स्यते तेप्स्यन्ते तेप्स्यसे तेप्स्यसे तेप्स्यद्वे तेप्स्यसे तेप्स्येथे तेप्स्यद्वे तेप्स्ये तेप्स्यावहे तेप्स्यामहे। लोट् लोट व्याख्याता कथयति लोडादौ तु तेपताम् अतेपत तेपेत लोटि आदौ वदामः। तेपतां तेपेतां तेपन्तां तेपस्व तेपेतां तेपध्वं तेपै तेपावहै तेपामहै। पुगन्धलौकतगुणः अत्रापि न विस्मर्तव्यः। ततश्च व्याख्याता लङः अपि एकं रूपं ददाति अतेपत। तर्हि कथं रूपाणि अतेपत अतेपताम् अतेपन्त अतेपत अतेपेताम् अतेपन्त अतेपथाः अतेपेथाम् अतेपध्वम् अतेपे अतेपावहे अतेपावहि अतेपामहि। सम्यक्। लिङः एकं रूपं ददाति तेपेत इति। तर्हि कथं रूपाणि तेपेत तेपेयातां तेपेरं तेपेथाः तेपेयाथां तेपध्वं तेपेय तेपावहे तेपेय तेपेवहि तेपेमहि। एवम् आत्मनेपदी खलु। अग्रे कथयति आशीर्लिङ्गे या सुठि तिप्सीष्ट इति रूपं वक्ष्यति। इति रूपम् अग्रे वक्ष्यते। तत्र लघुवतगुणे प्राप्ते सूत्रम् आरभ्यते। सूत्रमस्ति एवं लिङ्सि चावात्मनेपदेषु इति। तत्र लिङ्सिचौ इति प्रथमं पदं वर्तते। प्रथमाविभक्तेः द्विवचनान्तं वर्तते। आत्मनेपदेषु इति च सप्तम्यन्तं पदं भवति। व्याख्याता कथयति इको झल् इति हलन्ताच्च इति च सूत्रमनुवर्तते। असंयोगाल् लिट् इत्यतः किदित्यनुवर्तते। एवं खलु। इक इति सामीप्ये षष्ठी हलि अन्वेति। ततः इक्समीपादित्यादिना सूत्रार्थः द्रष्टव्यः। कथमुक्तः इक्समीपात् हलः परौ झलादी लिङ्। पुनः पठामि इक्समीपात् हलः परौ झलादी लिङ्गात्मनेपदपरः सिच च इत्येतौ कितौ स्तः। एवं खलु। इक् समीपात् हलः नाम इकः समीपे वर्तते यः हल् तस्मात् परतः वर्तेते यौ झलादी कौ लिङ् अपि च सिच्। तदेव खलु। लिङ्गात्मनेपदपरः नैव झलादी कौ लिङ् सः कीदृशः आत्मनेपदपरः नैव लिङ् सिच् च कितौ भवतः परन्तु यदा सः लिङ् सः च सिच् आत्मनेपदपरः भवति इत्येवं सूत्रार्थः अवगन्तव्यः। नैव परन्तु अत्र कथयन्नस्ति व्याख्याता आत्मनेपदपरकत्वं सिचः एव विशेषणं न तु लिङ्गः। ओहो तथा वा। तर्हि एवं विभजनीयं किम् इक्समीपात् हलः परौ झलादी कौ एकः लिङ् अपरः आत्मनेपदपरः सिच् इति एतौ कितौ स्तः। एवं सूत्रार्थः अवगन्तव्यः। यतोहि व्याख्याता कथयन्नस्ति आत्मनेपदपरकत्वं सिचः एव विशेषणं न तु लिङ्गः। लिङ्गादेशस्य आत्मनेपदस्य लिङ्गः परत्वासम्भवात् इति। नाम लिङ्गादेशः यः भवति कः आत्मनेपदः तस्य लिङ्गः परत्वासम्भवात्। सः तु लिङ्गः परतः न भवितुमर्हति यतोहि सः तु स्वयमेव लिङ् वर्तते इति भावः।
एवं खलु, अतः तदवधानं कर्तव्यम्। अस्तु, अग्रे कथयति। आम्, किद्वद्भावा कित्वादिदेशविधायकमिदं सूत्रं वर्तते इति तावदेव। अस्तु, मध्ये प्रत्युदाहरणानि कथयन्नस्ति व्याख्याता, अग्रे पश्यामः। उदाहरणं तु अत्र साधनीयमस्ति। तिप्सीष्ट इति कथयति। इकः किम्, एतानि प्रत्युदाहरणानि पश्चादेव चिन्तयामः वा इति मम भाति। अतः आदौ उदाहरणमेव साधयामः। तिप्सीष्ट इति अस्ति। तत्र उक्तं खलु, नाम अस्य प्रक्रियां जानीमः खलु वयं। तदेव तिप् भवति, तिप् इति धातुः वर्तते, ततः त प्रत्ययः भवति, लिङ्गः स्थाने एषः त, तत्र च किमुक्तं, स्यूटि सुटि, नाम तदेव स्यूडागमः भवति, सुडागमः अपि भवति, तिप्सीष्ट इति खलु साधनीयम्। अतः तिप् सीय स त, एवं खलु, यकारस्य लोपः भवति, तिप् सी स त। इदानीम् अत्र तदेव पुगन्तलघुपदस्य चैतन्येन तिप् इत्यत्र गुणः प्राप्तः भवति स्म, परन्तु तिप् सीयसत इत्यवस्थायाम् इदं प्रवर्तते। पश्यन्तु कः सूत्रार्थः। इक्समीपात् हलः परौ झलादी लिङ्, इक्समीपात् हल, इक्समीपस्थः हल्कः अस्ति पकारः, ततः परतः झलादिः लिङ्कः वर्तते सीयता, तस्य सकारः झल् प्रत्याहारेऽन्तर् भवति खलु। सीय लिङ्गेव वर्तते। कुतः? यतोहि यदागमपरिभाषाकारणात् लिङ्गः एव अवयवः, सः लिङ्गः विहितः इति कृत्वा। सम्यक्। अतः तदेव कथयन्नस्ति। लिङ्गात्मनेपदपरः सिच्च, तस्य तु उदाहरणम् अग्रे आगच्छेत्। सद्यः तु अत्र आशीर्लिङ्गे एव बुद्धिः कर्तव्या। तदेव न कितौ स्तः, तर्हि अत्र सीयत इति एतावान् भागः, सुडपि अस्ति, सीयसत इति एतावान् भागः कित्वं प्राप्नोति। कित्वं प्राप्नोति चेत् पुगन्तलघुपदस्य चैतन्येन प्राप्यमाणः गुणः क्ङिति चैतन्येन न भवति। अतः तिप्सी स्त षत्वं, तिप्शी ष्ट, तत्र नैव, तिप्सी द्वितीयस्य सुटः सकारस्य षत्वं, तिप्सीष्ट तकारस्य टवर्गत्वं, तिप्सीष्ट इति रूपं सिद्धं भवति। सम्यक्। ततश्च इकः इति षष्ठी। अस्तु, मूले उक्तं कित्वात् गुणः। तिप्सीष्ट, तिप्सीयातां, तिप्सीरन्, अन्यानि अपि सर्वाणि रूपाणि वदामः। तिप्सीष्ट, तिप्सीयास्तां, तिप्सीरन्, तिप्सीष्ठाः, तिप्सीयास्थां, तिप्सीध्वं, तिप्सीय, तिप्सीवहि, तिप्सीमहि। सम्यक्। इदानीम् आगच्छामः व्याख्यायां प्रत्युदाहरणानि यानि उक्तानि सन्ति तेषां चिन्तनं कुर्मः। किमुक्तम्? इकः किं, वः वक्षीष्ट, एवं खलु। तत्र इकः समीपात् हलः परौ झलादि इति, एवं खलु। लिङ् आत्मनेपदपरः सिच्च, झलादिः यः लिङ्, तर्हि वः इत्यत्र तु इकेव नास्ति खलु। ओहो, इक् नास्ति चेत् अन्या विप्रतिपत्तिः अस्ति। कथयति? सति तु कित्वे, यदि अत्रापि इक् समीपात् हलः परतः विद्यमानस्य लिङ्गः कित्वं स्यात्, तर्हि वचिसपि यजादीनाम् इति सम्प्रसारणं स्यात्। सम्प्रसारणे सति वक्षीष्ट इति रूपं न स्यात्, उक्षीष्ट इति अनिष्टं रूपं स्यात्। अतः इकः इत्येव उच्यते। वा न वा? इको झल् इत्यतः अनुवर्तते खलु, अतः अग्रे उच्यते। आत्मनेपदेषु इति किम्? सूत्रे उक्तं खलु, आत्मनेपदेषु परतः अद्राक्षीत् इति, एवं खलु। अत्र इक् अस्ति, दृश् धातुः भवति, इक् अस्ति, ततः परतः
हल् अपि अस्ति श, ततः परतः एषः अत्र सिच् वर्तते, लुङः विषयः। यः सिच् वर्तते सः किद्वद् भावं न प्राप्नोति। कुतः? यदि प्राप्नुयात् तर्हि किं स्यात् तद् कथयति अग्रे। किम् इह कित्वे सति सृजि दिशोर्झल्यमकिति अं न स्यात् इति। एवं खलु? अकिति इत्युच्यते। यदि कित्वम् अत्र सम्पन्नं तर्हि नूनमेव अनिष्टं रूपं स्यात् इति भावः। तर्हि एषः अं कस्य स्थाने भवति इति चेत् अनयोः सृज अपि च दृश इत्यनयोः अमागमः भवति कदा? झलादौ किति परतः इति। अमः अं मित् भवति, स अ इति अवशिष्यते। एवं खलु? अत्रापि अमागमः भवति अद्राक्षीत् इत्यस्य। अमागमं विना एतस्य सिद्धिः न सम्भवति। तच्च वयं विस्तरेण अग्रे पठिष्यामः। अम् अपेक्षितः, तदर्थम् अकित्परकत्वम् अपेक्षितम्। एतेन यदि कित्परकत्वं लब्धं, कित्वम् अत्र सिचः जातं, तर्हि अं न भविष्यति। अं न भविष्यति चेत् अद्राक्षीत् इत्यस्य रूपस्य सिद्धिर्न भविष्यति। अतः आत्मनेपदेषु इत्युक्तम्। अद्राक्षीत् इत्यत्र तु आत्मनेपदेषु इति नास्ति। अत्र तु परस्मैपदप्रत्ययः तिप् परतः भवति, तस्य इतश्चेत्यनेन इकारलोपः क्रियते। सम्यक्? अतः आत्मनेपदेषु इति उच्यते। अमागमविषये तु विस्तरेण दृशिर्प्रेक्षणे इति धातुपठनवेलायां ज्ञास्यते। तत्रापि लुङि। सम्यक्? अस्तु, इदानीं तिप् इति धातोः तत्र आम् अग्रे लुङि रूपम् उच्यमानं वर्तते। तत्र लुङि रूपं भवति अतिप्ता इति आदौ प्रथमं रूपं साध्यमानं वर्तते। व्याख्याता कथयति लुङस्तादेशः नाम तिप् ता च्लि तिप् च्लि त सिच् तिप् स् ता झलो झलि इति लोपः, सकारस्य लोपः। तिप्ता आत्मनेपदपरकत्वेन सिचः कित्वात् न लघुपदगुणः, अन्यथा लघुपदगुणः भवति स्म। एवं खलु? तिप्ता, एवं खलु? ततः अतिप्त इति रूपं जातं। सम्यक्? आम्, नाम अत्र किमुक्तं सूत्रार्थे? आत्मनेपदपरः सिच् च इत्येतौ कितौ स्तः इति इत्यस्ति। अतः सिचि परतः तत्र गुणः न भवति। अत्र प्रथमपुरुषस्य एकवचने सिच् न श्रूयते, अन्यत्र तु श्रूयते खलु? यत्र झलो झलि इत्यस्य प्रवृत्तिः नास्ति तथा वा? अतिप्त अतिप्साताम्, आमामाम्, अत्र तु सिच् श्रूयते। अतः अत्र गुणस्य निषेधः भवति। एकवचने अपि गुणस्य निषेधः तु भवत्येव। सिच् लुप्तश्चेदपि प्रत्ययलक्षणं समाश्रित्य गुणनिषेधः तत्र अवगन्तव्यः। अतिप्ता अतिप्सा अतिप्साताम् अतिप्सता, अत्र विशिष्टानि रूपाणि भवन्ति लुङि। अतिप्ता अतिप्साताम् अतिप्सता। अग्रे अतिप्ताः अतिप्साताम् अतिब्ध्वम्। एवं खलु? अतिप्सि अतिप्स्वहि अतिप्स्महि, एवं रूपाणि अत्र अवगन्तव्यानि। समीचीनं। ततः अग्रे एषः तु तेपृधातोः विशेषः उक्तः, नैव तिपृधातोः विशेषः उक्तः। व्याख्याता अग्रे कथयति अथ तेपृधातोः एदुपधत्वस्य प्रयोजनमाह तितेप इति। तत्तु लिटि, परन्तु आदौ लटि रूपाणि अत्र वदामः। लटि तु समानानि एव रूपाणि। यथा तिपधातोः रूपाणि आसन् तद्वदेव अत्रापि रूपाणि। कथं? तेपते तेपेते तेपन्ते तेपसे तेपेथे तेपद्वे तेपे तेपावहे तेपामहे। किं कथयति व्याख्याता? तेपृधातोः एदुपधत्वस्य प्रयोजनमाह तितेप। कथयति इदुदुपधत्वे च कित्वात् गुणो न स्यात् इति भावः। नाम इदुदुपधत्वे सति तु अस्माभिः तत्र तितिपे इति रूपं खलु साधितम्।
अत्र तु धातौ एव एकारः वर्तते, तथा तितेपे इति भविष्यति। अतः कथं रूपाणि लिटि तितेपे तितेपाते तितेपिरे तितेपिषे तितेपाथे तितेपिध्वे तिते तितेपे तितेपिबहे तितेपिमहे भारद्वाजनियमात् इट् इति वा। तो एषः धातुः अपि अनुदात्तः एव वा इति एतस्मिन् विषये न एषः नास्ति अनुदात्ते। यथा यदि भवति स्म तर्हि निर्देशः क्रियते स्म। एषः सेट् एव तदेव कथने अस्ति, व्याख्याता कथने अस्ति। सेट् कोऽयमिति सूचयति तेपिता प्रयोगेणैव सेट् कत्वं सूच्यमानं वर्तते। अतः लुटि कथं ते पिता ते पितारौ ते पितारः ते पितासि ते पितास्थः ते पितास्थ ते पितास्मि ते पितास्वः ते पितास्मः। लृट् ते पिष्यते ते पिष्येते ते पिष्यन्ते ते पिष्यसि ते पिष्येथे ते पिष्यध्वे ते पिष्यते पिष्यावहे ते पिष्यामहे। अग्रे तत्र लोट् भवति खलु, ते पतां ते पेतां ते पिता। मया लुटः रूपाणि शुद्धानि उक्तानि वा? ते पिता ते पितारौ ते पितारः ते पितासे ते पितासाथे ते पिताद्वे ते पिताहे ते पितास्वहे ते पितास्महे। लृटः अपि शुद्धानि उक्तानि किल। ते पिष्यते ते पिष्येते ते पिष्यन्ते ते पिष्यसे ते पिष्येथे ते पिष्यध्वे ते पिष्यते पिष्यावहे ते पिष्यामहे। अर्थात् परस्मैपदित्वेन सम्मिश्रणं तु न कृतवान् किल। अस्तु, कदाचित् भ्रमः जायते। अस्तु, इदानीं लोट् ते पतां ते पेतां ते पन्तां ते पस्व ते पेतां ते पध्वं ते पै ते पावहि ते पामहै। लङ् अते पत अते पताम् अते पत अते पेताम् अते पन्त अते पथाः अते पेधाम् अते पध्वम् अते पे अते पावहि अते पामहि। एवं खलु। ततश्च लिङ् ते पेत ते पेयातां ते पेरन् ते पेथाः ते पेयाथां ते पेध्वं ते पेय ते पेवहि ते पेमहि। आशीर्लिङ् मूले व्याख्यात्रा आशीर्लिङ्गः रूपं प्रदत्तं वर्तते। एकं पश्यन्तु। ते पिशिष्ट ते पिशिष्ट ते पिशीयास्तां ते पिशीरन् ते पिशिष्ठाः ते पिशीयास्थां ते पिशीध्वं ते पिशीय ते पिशीवहि ते पिशीमहि। लुङः अपि रूपं दत्तम्। अते पिष्ट अते पिशाताम् अते पिशत अते पिष्ठाः अते पिशाताम् अते पिड्ढुम् अते पिषि अते पिष्वहि अते पिष्महि। लृङः अपि अत्र न दत्तमस्ति, परन्तु वक्तव्यम्। अते पिष्यत अते पिष्येताम् अते पिष्यन् अते पिष्यथाः अते पिष्येथाम् अते पिष्यध्वम् अते पिष्य अते पिष्य अते पिष्ये अते पिष्यावहि अते पिष्यामहि। एवं रूपाणि भवन्ति। तत्र लङि लङ्लकारे अतेपताम् अतेपताम् अतेपत अतेपेताम् एवं खलु भवति। मध्यमपुरुषस्य द्विवचने च अतेपेतां सम्यक् तथैव। अस्तु, तदनन्तरम् एवम् अग्रे पिष्टृधातोस्तु क्षन्तव्यः ष्टिप्र एतावत् अस्माभिः तिप्र तेप्र इत्यनयोः रूपाणि उक्तानि। ष्टिप्र ष्टेप्र इति अस्ति अग्रे। ष्टिप्र कथयति ष्टिप्रधातोस्तु धात्वादेशः सः इति सत्वे ष्टुत्वनिवृत्त्या लटि स्तेपते इति रूपं सिद्धवत् कृत्य लिटिरूपमाः। अस्तु, लिटि कथयति, परन्तु वयं तु लटि अपि रूपम् अत्र कथयामः। सम्यक्। तर्हि अत्र अस्य रूपाणि ष्टिप् इति अर्थात् धात्वादेशः सः इति कृत्वा स्तिप् इति जायते खलु धातु, तत्र लघुपदगुणः भवति। अतः स्तेपते स्तेपेते स्तेपन्ते स्तेपसे स्तेपेथे स्तेपध्वे स्तेपे स्तेपावहे स्तेपामहे। सम्यक्। लिटि रूपमाः इति उक्तं खलु व्याख्यात्रा। तिष्टिप मूले तिष्टिपे इत्युक्तं खलु। अतः तदेव स्तिप् स्तिप् ए ति स्तिप् ए षट्पूर्वाह्वयः इति खलु। ति स्तिप् ए षत्वं तिष्टिप् ए तिष्टिपे
एवं खलु। तदेव व्याख्याता कथने अस्ति षट्पूर्वाहकः इति तकारः शिष्यते षकारस्य निवृत्तौ ष्टुत्वनिवृत्तेः कित्वान्न गुणः एवं खलु। अपि च आदेशप्रत्ययोः इत्यनेन द्वितीयस्य सकारस्य नाम स्तिप् इत्यत्र विद्यमानस्य सकारस्य षकारः भवति, ततः तकारस्य ष्टुत्वेन टकारः लभ्यते। अतः तिष्टिपे तिष्टिपाते तिष्टिपिरे तिष्टिपिषे एवं खलु मध्यमपुरुषस्य एकवचने तिष्टिपिषे तिष्टिपाथे तिष्टिपिध्वे तिष्टिपे तिष्टिपिवहे तिष्टिपिमहे एवं किल। तदेव मध्यमं तत्र तिष्टिपे तिष्टिपाते तिष्टिपिरे इति ष्टिप् धातोः रूपाणि उक्तानि। तदनन्तरम् अस्य मूले यानि रूपाणि आरब्धानि वर्तन्ते तानि ष्टेपृधातोः लिटः रूपाणि वर्तन्ते। व्याख्यात्रापि ष्टेपृधातोः लिटः विषये उच्यमानं वर्तते। ष्टिपृधातोः अस्माभिः अन्यानि रूपाणि आदौ वक्तव्यानि। तर्हि लुटि कथं स्तेपिता स्तेपितारौ स्तेपितारः स्तेपितासे स्तेपितासे स्तेपितासाथे स्तेपिताध्वे स्तेपिताहे स्तेपितास्वहे स्तेपितास्महे। लृट् स्तेपिष्यते स्तेपिष्येते स्तेपिष्यन्ते स्तेपिष्यसे स्तेपिष्येते स्तेपिष्यद्वे स्तेपिष्ये स्तेपिष्यावहे स्तेपिष्यामहे। लोट् स्तेपतां स्तेप्यतां स्तेपन्तां स्तेपस्व स्तेपेथां स्तेपध्वं स्तेपे नैव स्तेपै स्तेपावहै स्तेपामहै लङ् अस्तेपता अस्तेपेताम् अस्तेपन्त अस्तेपथाः अस्तेपेथाम् अस्तेपध्वम् अस्तेपे अस्तेपावहि अस्तेपामहि लिङ् स्तेपेत स्तेपेयातां स्तेपेत स्तेपेयातां स्तेपेरन् स्तेपेथाः स्तेपेयाथां स्तेपेध्वं स्तेपेय स्तेपेवहि स्तेपेमहि। आशीर्लिङ् स्तेपिशिष्ट स्तेपिशीयास्तां स्तेपिशीरन् स्तेपिशिष्टाः स्तेपिशीयास्थां स्तेपिशीध्वं स्तेपिशीय स्तेपिशीवहि स्तेपिशीमहि। ततः लङ् अस्तेपिष्ट क्षन्तव्य लुङ् अस्तेपिष्ट अस्तेपिषाताम् अस्तेपिषत अस्तेपिष्ठाः अस्तेपिषाथाम् अस्तेपिड्ध्वम् अस्तेपिषि अस्तेपिष्वहि अस्तेपिष्महि। लृङ् अस्तेपिष्यत अस्तेपिष्यताम् अस्तेपिष्यन्त अस्तेपिष्यथाः अस्तेपिष्यथाम् अस्तेपिष्यथाः अस्तेपिष्यथाम् अस्तेपिष्यध्वम् अस्तेपिष्ये अस्तेपिष्यावहि अस्तेपिष्यामहि। सम्यक्। अग्रे वर्तते धातुः मूले पश्यन्तु ष्टेपृ क्षरणार्थेषु अग्रिमः चतुर्थः ष्टेपृ इति धात्वादेः शः यतोहि तत्र किमुच्यते एषः शोपदेशः एषः धातुः इति ष्टेपृ इति। तर्हि अस्य ष्टेपृ इत्यस्य धातोः रूपाणि तदेव धातुषु तु अत्र भेदः नास्ति। यत् पूर्वं लघुवत् गुणः जातः अत्र आदौ एव एकारः वर्तते, लिटि भेदः भविष्यति। आं तर्हि कथं रूपाणि स्तेपते स्तेपेते स्तेपन्ते स्तेपसे स्तेपसे स्तेपेथे स्तेपध्वे स्तेपे स्तेपावहे स्तेपामहे। तिष्टेपे इति मूले एकं रूपं दत्तं वर्तते। व्याख्यात्रापि तत्र उक्तं ष्टेपृधातोः रूपम्। तर्हि तिष्टेपे इत्येतस्मिन् तिष्टिपे पूर्वं तिष्टिपे तिष्टिपाते तिष्टिपिरे इति आसन्। अधुना तिष्टेपे तिष्टेपाते तिष्टेपिरे इति भविष्यति। यतोहि किञ्चिचैत्यनेन पूर्वं गुणः न भवति स्म। अत्र तु एकारः धातावेव वर्तते इति कृत्वा तिष्टे टे इति एकारः श्रूयते इति भेदः। अतः तिष्टेपे तिष्टेपाते तिष्टेपिरे तिष्टेपिषे तिष्टेपाथे तिष्टेपिध्वे तिष्टेपे तिष्टेपिवहे तिष्टेपिमहे। तदनन्तरम् अग्रे भवति लोट् लुट्। तद् प्रायः पूर्वदेव भवति। तथापि वदामः स्तेपिता स्तेपितारौ स्तेपितारः स्तेपितासि स्तेपितास्थ स्तेपितास्थ स्तेपितास्मि स्तेपितास्वः स्तेपितास्मः। लृट्
स्ते पिष्यते स्ते पिष्यते स्ते पिष्यन्ते स्ते पिष्यसे स्ते पिष्यते स्ते पिष्यद्वः स्ते पिष्ये स्ते पिष्यावहे स्ते पिष्यामहे लोट स्ते पतां स्ते पेतां स्ते पन्तां स्ते पस्व स्ते पेथां स्ते पध्वं स्ते पैस्ते पावहि स्ते पामहि लङ् अस्ते पता अस्ते पेताम् अस्ते पन्ता अस्ते पथाः अस्ते पेथाम् अस्ते पध्वम् अस्ते पे अस्ते पावहे अस्ते पामहे विधिलिङ् स्ते पेत स्ते पेयातां स्ते पेरन् स्ते पेथाः स्ते पेयाथां स्ते पेध्वं स्ते पेय स्ते पावहि स्ते पामहि एवं नैव स्ते पेय स्ते पे वहि स्ते पे महि लिङ् आशीलिङ्गि स्ते पिशीष्ट स्ते पिशीयास्तां स्ते पिशीरन् स्ते पिशीष्टाः स्ते पिशीयास्थां स्ते पिशीरन् स्ते पिशीध्वं स्ते पिशीय स्ते पिशीवहि स्ते पिशीमहि लुङ् अस्ते पिष्ट अस्ते पिशाताम् अस्ते पिशत अस्ते पिष्ठाः अस्ते पिशाथाम् अस्ते पिड्ध्वम् अस्ते पिषि अस्ते पिष्वहि अस्ते पिष्महि लृङ् अस्ते पिष्यता अस्ते पिष्यताम् अस्ते पिष्यन्त अस्ते पिष्यः अस्ते पिष्यथाः अस्ते पिष्येथाम् अस्ते पिष्यध्वम् अस्ते पिष्यावहि अस्ते पिष्यामहि सम्यक् अग्रे ते प्रकम्पने च इति कथयति चात् क्षरणे नाम क्षरणार्थेऽपि भवति कथयति वस्तुतस्तु चकारेण क्षरणार्थस्य लाभात् पूर्वत्र अस्य पाठस्त्यक्तुं शक्यः इति ते एवमेवमेवं पूर्वत्र तिप्रूपेण अस्य पाठः न क्रियते चेदपि क्लेशो नास्ति इति कथयति परन्तु लिटि भेदः भवति खलु नैव ष्टेप्र इति तेप्र कम्पने च एवं नैव पूर्वं तेप्र इति धातुः पठितः एव खलु क्षरणार्थे अपि समानः एव धातुः अतः अत्रापि पठ्यमानः वर्तते तेप्र कम्पने च इत्युच्यते नाम कम्पनार्थे अपि भवति इति भावः वा न वा परन्तु तर्हि पूर्वं त्यक्तुं शक्यते नाम अत्रैव चकारेण अर्थद्वयं लभ्यते खलु अतः पूर्वमपि किमर्थं पठनीयः अयं धातुः इति भावः सम्यक् कथयति केचित् देप्र इति वर्गतृतीयादिं पठन्ति इति केचन देप्र इति रूपेण एतं धातुं पठन्ति इति अस्तु तर्हि तेप्रुरूपेण तु अस्माभिः उक्तः एव अयं धातुः वयं देप्रुरूपेण कथा पठामः अस्तु तर्हि देपते देपेते देपन्ते देपसे देपेथे देपद्वे देपे देपावहे देपामहे लिटि दिदेपे दिदेपाते दिदेपिषे दिदेपाथे दिदेपिद्वे दिदेपे दिदेपिवहे दिदेपिमहे लुट् देपिता देपितारो देपितारः देपितासि देपितास्तः देपितास्तः देपितास्मि देपितास्वः देपितास्मः लृट् देपिष्यते देपिष्येते देपिष्यन्ते देपिष्यसे देपि नैव पुनः लुट् वदामि मया असङ्गतमुक्तं देपिता देपितारो देपितारः देपितासे देपितासाथे देपिताद्वे देपिताहे देपितास्वहे देपितास्महे लृट् देपिष्यते देपिष्येते देपिष्यन्ते देपिष्यसे देपिष्येथे देपिष्यद्वे देपिष्ये देपिष्यावहे देपिष्यामहे लोट् देपतां देपतां देपेतां देपन्तां देपस्व देपेथां देपध्वं देपै देपावहै देपामहै सम्यक् तदनन्तरं लङ् अदेपता अदेपेताम् अदेपन्त अदेपथाः अदेपेथाम् अदेपध्वम् अदेपै अदेपावहि अदेपामहि लिङ् देपेत देपेयातां देपेरन् देपेथाः देपेयाथां देपेध्वं देपेय देपेवहि देपेमहि आशीलिङ् देपिशिष्ट देपिशीयास्तां देपिशीरन् देपिशिष्टाः देपिशीयास्तां देपिशीध्वं देपिशीय देपिशीवहि देपिशीमहि लुङ् अदेपिष्ट अदेपिषाताम् अदेपिषत अदेपिष्ठाः अदेपिषाथाम् अदेपिड्ध्वम् अदेपिषि अदेपिष्वहि अदेपिष्महि लृङ् अदेपिष्यत अदेपिष्येताम् अदेपिष्यन्त अदेपिष्यथाः अदेपिष्यथाम् अदेपिष्यध्वम् अदेपिष्ये अदेपिष्यावहि अदेपिष्यामहि सम्यक् ततः अग्रे कथयति व्याख्याता तु अग्रे गत्वा एव किञ्चित् कथयति आदौ तत्र उक्तं मूले पश्यामः ग्लेपृदैन्ये ग्लेपते अस्य रूपाणि आदौ वदामः ग्लेपते ग्लेपेते ग्लेपन्ते ग्लेपसे ग्लेपध्वे ग्लेपसे ग्लेपेथे ग्लेपध्वे ग्लेपे ग्लेपावहे ग्लेपामहे सम्यक् तदनन्तरं लिट् तदेव
ग्लेप ग्लेप ए, गे ग्लेप ए, जे ग्लेप ए, जि ग्लेप ए, ह्रस्वः ए च ह्रस्वादेश इत्यादिकं कर्मं कृत्वा जिग्लेपे इति रूपं भवति। अतः जिग्लेपे जिग्लेपे जिग्लेपाथे जिग्लेपिरे, जिग्लेपिषे जिग्लेपाथे जिग्लेपिध्वे जिग्लेपे जिग्लेपिवहे जिग्लेपिमहे। लुट् ग्लेपिता ग्लेपितारो ग्लेपितारः ग्लेपितास्य ग्लेपितासाथे ग्लेपिताध्वे ग्लेपिताहे ग्लेपितास्वहे ग्लेपितास्महे। लृट् ग्लेपिष्यते ग्लेपिष्येते ग्लेपिष्यन्ते ग्लेपिष्यसे ग्लेपिष्येथे ग्लेपिष्यद्वे ग्लेपिष्ये ग्लेपिष्यावहे ग्लेपिष्यामहे। लोट् ग्लेपतां ग्लेपेतां ग्लेपन्तां ग्लेपथां ग्लेपस्व ग्लेपेथां ग्लेपध्वं ग्लेपे ग्लेपै ग्लेपावहै ग्लेपामहै। लङ् अग्लेपत अग्लेपेताम् अग्लेपन्त अग्लेपथाः अग्लेपेथाम् अग्लेपध्वम् अग्लेपे अग्लेपावहि अग्लेपामहि। लङ् ग्लेपेत ग्लेपेयातां ग्लेपेरन् ग्लेपेथाः क्षन्तव्य लिङ् ग्लेपेत ग्लेपेयातां ग्लेपेरन् ग्लेपेथाः ग्लेपेयाथां ग्लेपेध्वं ग्लेपेय ग्लेपेवहि ग्लेपेमहि। आशीर्लिङ् ग्लेपिशीष्ठ ग्लेपिशीयास्तां ग्लेपिशीरन् ग्लेपिशीष्ठाः ग्लेपिशीयास्तां ग्लेपिशीध्वं ग्लेपिशीय ग्लेपिशीवहि ग्लेपिशीमहि। लुङ् अग्लेपिष्ठ अग्लेपिशाताम् अग्लेपिषत अग्लेपिष्ठाः अग्लेपिशाथाम् अग्लेपिध्वम् अग्लेपिषि अग्लेपिष्वहि अग्लेपिष्महि। लृङ् अग्लेपिष्यत अग्लेपिष्येत् अग्लेपिष्यत अग्लेपिष्येताम् अग्लेपिष्यन्त अग्लेपिष्यथाः अग्लेपिष्येथाम् अग्लेपिष्यध्वम् अग्लेपिष्य अग्लेपिष्यावहे अग्लेपिष्यावहि अग्लेपिष्यामहि। दैन्यार्थे अयं धातुः आसीत्। सम्यक्। ट्वे प्रकम्पने इत्यस्ति। तर्हि कथं रूपाणि? टु इत्यस्य आदिनि टुडपः इत्यनेन इति संज्ञा भवति। किञ्च तत्र ऋ इत्यस्य तु उपदेशे जननासिक इत्यनेन इति संज्ञा भवति। अवशिष्यते वेपु इति। तस्य लटि त शपि ते शपि अर्थात् त प्रत्यये शपि च वेपते इति रूपं। तर्हि लङि वेपते वेपेते वेपन्ते वेपसे वेपेथे वेपध्वे वेपे वेपावहे वेपामहे। ततः अग्रे लिट् भवति। लिटि वेपिता नैव विप वेप वेप ए वेवेप ए विवेप ए विवेपे विवेपाथे विवेपिरे विवेपिषे विवेपाथे विपेपिध्वे विवेपे विवेपिवहे विवेपिमहे। लोटि वेपिता वेपितारो वेपितारः वेपितासे वेपितासाथे वेपिताध्वे वेपिताहे वेपितास्वहे वेपितास्महे। लृट् वेपिष्यते वेपिष्येते वेपिष्यन्ते वेपिष्यसे वेपिष्येथे वेपिष्यध्वे वेपिष्ये वेपिष्यावहे वेपिष्यामहे। लोट् वेपतां वेपेतां वेपन्तां वेपथां वेपस्व वेपेथां वेपध्वं वेपै वेपावहै वेपामहै। ततः लङ् अवेपत अवेपेताम् अवेपन्त अवेपथाः अवेपेथाम् अवेपध्वम् अवेपे अवेपावहि अवेपामहि। विधिलिङ् वेपेत वेपेयातां वेपेरन् वेपेथाः वेपेयाथां वेपेध्वं वेपेय वेपेवहि वेपेमहि। आशीर्लिङ् वेपिशीष्ठ वेपिशीयास्तां वेपिशीरन् वेपिशीष्ठाः वेपिशीयास्थां वेपिशीध्वं वेपिशीय वेपिशीवहि वेपिशीमहि। लुङ् अवेपिष्ठ अवेपिशाताम् अवेपिषत अवेपिष्ठाः अवेपिशाथाम् अवेपिध्वम् अवेपिषि अवेपिष्वहि अवेपिष्महि। लृङ् अवेपिष्यत अवेपिष्येताम् अवेपिष्यन्त अवेपिष्यथाः अवेपिष्येथाम् अवेपिष्यध्वम् अवेपिष्य अवेपिष्यावहि अवेपिष्यामहि। सम्यक्। इत्येवं रूपेण अत्र भवन्ति रूपाणि वेप्रकम्पने इति अर्थे। अकर्मकः भवति। अहं वेपे अर्थात् अहं कम्पनम् अहं कम्पे इति भावः। अग्रे केप्र गेप्र ग्लेप्र च चातकम्पे गतौ च। व्याख्याता कथयति अनुक्तसमुच्चयार्थश्चकार इति भावः। तदेव यः विषयः नोक्तः यः अर्थः नोक्तः कः गत्यर्थकः तस्य समुच्चयार्थः अपि चकारः कृतः। एतच्च टुवेप्र केप्र गेप्र क्लेप्र कम्पने इत्येव सिद्धे पृथक् पाठः लभ्यते इति।
पृथक्तया पाठात् लभ्यते इति भावः, गत्यर्थोऽपि इति भावः। सूत्रविभागादिति स्वामी। सूत्रविभागः कः अभीष्टः स्यात्? सूत्रविभागादिति स्वामी नाम तत्र सूत्रविभागः कः अभीष्टः स्यात्? सूत्रपाठः, सूत्रं नाम धातुसूत्रं, धातुनिर्देशपरं सूत्रमिति भावः। एतदपि सूत्रमेव भवति। किं? ग्लेपृदैन्ये इति सूत्रमस्ति एकं, वेपृ कम्पने, ट्वेपृ कम्पने इत्यपि सूत्रं वर्तते। ततः अग्रिमं सूत्रं किं? तत्र केपृ गेपृ ग्लेपृ च चात् कम्पने गतौ च न, एवं रीत्या तत्र अर्थनिर्देशनं अर्थनिर्देशसहितस्य धातोः अथवा बहूनां धातूनाम् एकेन एव अर्थेन निर्देशः, तदपि धातुसूत्रक्रमविशेषः सः भवति इति भावः। अतः पृथक्तया अत्र सूत्रद्वयं कृतं, नाम ट्वेपृ कम्पने इति एकं सूत्रं कृतं, तदनन्तरं केपृ गेपृ ग्लेपृ च इति पृथक् सूत्रं कृतम्। इति पृथक् सूत्रकरणादपि अत्र नाम पृथक् सूत्रकरणसामर्थ्यात् अत्र कम्पनार्थः तु अस्ति एव, गत्यर्थकोऽपि भवति इति क्षीरस्वामी महोदयः कथयति। मैत्रेयस्तु चकारम् अन्तरेण पठित्वा कम्पने इत्यपेक्षते इति आह। मैत्रेयः इत्याख्यः आचार्यः वर्तते, सः तु किं कथयति? चकारम् अन्तरेण पठित्वा, नाम चकारं विना अपि पठित्वा कम्पने इत्यपेक्षते। कम्पने एव एते धातवः वर्तन्ते। कम्पनार्थः अत्र चकारस्य अपठनेनापि सिद्धो भवति इति कथयति इति मैत्रेयस्य अभिप्रायः। अर्थभेदात् इति कोक्तं? सूत्रविभागादिति स्वामी। ग्लेपेः अर्थभेदात् पुनः पाठः। ग्लैपृदैन्येति पूर्वं पठितम्, इह तु अर्थभेदात् पुनः पाठः। अन्यथा ग्लेपृदैन्यकम्पने गतौ चेति गौरवं स्यादिति भावः इति। अर्थभेदः वर्तते, अतः अत्र पठितः अयं ग्लेपृ इति धातुः। यतोहि पूर्वं दैन्यार्थः वर्तते, अत्र तु कम्पनार्थः गत्यर्थोऽपि लब्धः इति भावः सम्यक्। अतः एते सिद्धान्ताः अत्र पठिताः। अधुना सिद्धान्तान् ज्ञात्वा एकैकस्य धातोः रूपाणि अत्र वक्तव्यानि। आदौ केपृ इति धातोः रूपाणि वदामः। केपते केपेते केपन्ते केपथे केपेथे केपेत् केपध्वे केपे केपावहे केपामहे। लिट् चिकेपे चिकेपाते चिकेपिरे चिकेपिषे चिकेपाथे चिकेपिध्वे चिकेपे चिकेपिवहे चिकेपिमहे। लुट् केपिता केपितारो केपितारः केपितासे केपितासाथे केपिताध्वे केपिताहे केपितास्महे केपितास्महे। लृट् केपिष्यते केपिष्येते केपिष्यन्ते केपिष्यसे केपिष्येथे केपिष्यध्वे केपिष्ये केपिष्यावहे केपिष्यामहे। लोट् केपतां केपेतां केपन्तां केपस्व केपेतां केपध्वं केपै केपावहै केपामहै। लङ् अकेपत अकेपेताम् अकेपन् अकेपन्त अकेपथाः अकेपेथाम् अकेपध्वम् अकेपै अकेपे अकेपावहि अकेपामहि। लिङ् केपेत केपेयादां केपेरन् केपेथाः केपेयाथां केपेध्वं केपेय केपेवहि केपेमहि। आशिलिङ् केपिशिष्ट केपिशियास्तां केपिशीरन् केपिशिष्टाः केपिशियास्तां केपिशीध्वं केपिशीय केपिशीवहि केपिशीमहि। लम् अकेपिष्ट अकेपिषाताम् अकेपिषत अकेपिष्ठाः अकेपिषाथाम् अकेपिध्वम् अकेपिषि अकेपिष्वहि अकेपिष्महि। आशीर्लिङ् अके नैव लृङ् लकारः अकेपिष्यत, इतः पूर्वं लुङ् उक्तः खलु, अधुना लृङ्। अकेपिष्यत अकेपिष्येताम् अकेपिष्यन्त अकेपिष्यथाः अकेपिष्येथाम् अकेपिष्यध्वम् अकेपिष्ये अकेपिष्यावहि अकेपिष्यामहि इत्येवम् इमानि रूपाणि भवन्ति। अन्ये ये अग्रे धातवः वर्तन्ते तेषां रूपाणि वयम् अग्रिमे पाठे वदिष्यामः। अधुना अत्रैव मङ्गलं कुर्मः। आम्, तत्र श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तौष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्य अस्य अस्माकं क्रमे एषः
अष्टाशीतितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।